अथ षष्ठोऽध्यायः मनुस्मृतिः। एवं गृहाश्रमे स्थित्वा विधिवत् स्नातको द्विजः वने वसेत्तु नियतो यथावद्विजितेन्द्रियः। अतः परं प्रवक्ष्यामि धर्मं वैखानसाश्रमम् वन्यमूलफलानां च विधिं ग्रहणमोक्षणे। गृहस्थस्तु यदा पश्येत् वलीपलितमात्मनः अपत्यस्यैव चापत्यं तदारण्यं समाश्रयेत्। संत्यज्य ग्राम्यमाहारं सर्वं चैव परिच्छदं पुत्रेषु भार्यां निक्षिप्य वनं गच्छेत् सहैव वा। अग्निहोत्रं समादाय गृह्यं चाग्निपरिच्छदम् ग्रामादरण्यं निःसृत्य निवसेन्नियतेन्द्रियः। मुन्यन्नैर्विविधैर्मेध्यैः शाकमूलफलेन वा एतानेव महायज्ञान् निर्वपेद्विधिपूर्वकम्। फर्स्ट to fifth श्लोका of sixth अध्याय मनुस्मृति। वसितचर्मचीरं वा सायं स्नायात् प्रगे तथा जटाश्च बिभ्रूयान्नित्यं श्मश्रुलोमनखानि च। यद्भक्ष्यं स्यात्ततो दद्यात् बलिं भिक्षां च शक्तितः। अम्मूलफलभिक्षाभिः अर्चयेदाश्रमागतान् स्वाध्याये नित्ययुक्तः स्यात् दान्तो मैत्रः समाहितः। दाता नित्यमना दाता सर्वभूतानुकम्पकः वैतानिकं च जुहुयात् अग्निहोत्रं यथाविधि। दर्शमस्कन्दयन् पर्व पौर्णमासं च योगतः वृक्षेष्ट्याग्रयणं चैव चातुर्मास्यानि चाहरेत्। उत्तरायणं च क्रमशो दाक्षस्यायनमेव च। 6th to 10th श्लोका of 6th अध्याय मनुस्मृति। वासन्तशारदैर्मेध्यैः मुन्यन्यैः स्वयमाहृतैः पुरोडाशांश्च रूंश्चैव विधिवन्निर्वपेत् पृथक्। देवताभ्यस्तु तद्धुत्वा वन्यं मेध्यतरं हविः शेषमात्मनि युञ्जीत लवणं च स्वयं कृतं। स्थलजौदकशाकानि पुष्पमूलफलानि च मेध्यवृक्षोद्भवान् यद्यात् स्नेहांश्च फलसम्भवान्। वर्जयेन्मधुमांसं च भौमानि कवकानि च भूस्तृणं शिघ्रुकं चैव श्लेष्मातकफलानि च। त्यजेदाश्वयुजे मासि मुन्यन्नं पूर्वसञ्चितं जीर्णानि चैव वासांसि शाकमूलफलानि च। 11th to 15th श्लोका of 6th अध्याय मनुस्मृति। न फालकृष्टमश्नीयात् उत्सृष्टमपि केनचित् न ग्रामजातान्यार्तोऽपि मूलानि च फलानि च। अग्निपक्वाशनो वा स्यात् कालपक्वभुगेव वा अश्मकुट्टो भवेद्वापि
दन्तोलूखलिकोऽपि वा सद्यः प्रक्षालको वा स्यात् माससञ्चयिकोऽपि वा षण्मासनिचयो वा स्यात् समानिचय एव वा नक्तं चान्नं समश्नीयात् दिवा व्याहृत्य शक्तितः चतुर्थकालिको वा स्यात् स्याद्वाप्यष्टमकालिकः चान्द्रायणविधानैर्वा शुक्लकृष्णे च वर्तयेत् पक्षान्तयोर्वाप्यश्नीयात् यवागोङ्क्वथितां सकृत् यतः पत्रं समादद्यात् न ततः पुष्पमाहरेत् यतः पुष्पं समादद्यात् न ततः फलमाहरेत् 16th to 20th shloka of 6th adhyaya Manusmriti. पुष्पमूलफलैर्वापि केवलैर्वर्तयेत् सदा कालपक्वैः स्वयं शीर्णेः वैखानसमते स्थितः भूमौ विपरिवर्तेत तिष्ठेद्वा प्रपदैर्दिनं स्थानासनाभ्यां विहरेत् सवनेषूपयन्नपः ग्रीष्मे पञ्चतपास्तु स्यात् वर्षास्वभ्रावकाशिकः आर्द्रवासास्तु हेमन्ते क्रमशो वर्धयंस्तपः उपस्पृशंस्त्रिश्रवणं पितॄन् देवांश्च तर्पयेत् तपश्चरंश्चोग्रतरं शोषयेद्देहमात्मनः अग्नीनात्मनि वैतानान् समारोप्य यथाविधि अनग्निरनिकेतः स्यात् मुनिर्मूलफलाशनः 21st to 25th shloka of 6th adhyaya Manusmriti. अप्रयत्नः सुखार्थेषु ब्रह्मचारीधराशयः शरणेष्वममश्चैव वृक्षमूलनिकेतनः तापसेष्वेव विप्रेषु यात्रिकं भैक्ष्यमाहरेत् गृहमेधिषु चान्येषु द्विजेषु वनवासिषु ग्रामादाहृत्य वाष्णीयात् अष्टौ ग्रासान् वने वसन् प्रतिगृह्य पुटेनैव पाणिना शकलेन वा एताश्चान्याश्च सेवेत दीक्षा विप्रो वने वसन् विविधाश्चोपनिषदीः आत्मसंशुद्धये श्रुतीः ऋषिभिर्ब्राह्मणैश्चैव गृहस्थैरेव सेविताः विद्यातपोविवृद्ध्यर्थं शरीरस्य च शुद्धये 26th to 30th shloka of 6th adhyaya Manusmriti. अपराजितां वास्थाय व्रजेद्दिशमजिह्मगः अनिपाताच्छरीरस्य युक्तो वार्यनिलाशनः आसां महर्षिचर्याणां त्यक्त्वान्यतमयातनुं वीतशोकभयो विप्रो ब्रह्मलोके महीयते वनेषु च विहृत्यैवं तृतीयं भागमायुषः चतुर्थमायुषो भागं त्यक्त्वा सङ्गान् परिव्रजेत्
आश्रमादाश्रमं गत्वा हुतः मोजितेन्द्रियः भिक्षाबलिपरिश्रान्तः प्रव्रजन् प्रेत्य ऋणानि त्रीण्यपाकृत्य मनोमोक्षे निवेशयेत् अनपाकृत्य मोक्षन्तु सेवमानो व्रजत्यधः 31st to 35th shloka of 6th adhyaya Manusmriti. Adhitya vidhivedvedan putranschoत्पाद्य धर्मतः इष्ट्वा च शक्तितो यज्ञैः मनोमोक्षे निवेशयेत् अनधीत्य द्विजो वेदान् अनुत्पाद्य तथा सुतान् अनिष्ट्वा चैव यज्ञैश्च मोक्षमिच्छन् व्रजत्यधः प्रजापत्यां निरुप्येष्टिं सर्ववेदसदक्षिणाम् आत्मन्यज्ञीन् समारोप्य ब्राह्मणः प्रव्रजेद्गृहात् यो दत्त्वा सर्वभूतेभ्यः प्रव्रजत्यभयं गृहात् तस्य तेजोमया लोका भवन्ति ब्रह्मवादिनः यस्मादण्वपि भूतानां द्विजान्नोत्पद्यते भयं तस्य देहाद्विमुक्तस्य भयं नास्ति कुतश्चन 36th to 40th shloka of 6th adhyaya Manusmriti. अगरादभिनिष्क्रान्तः पवित्रोपचितो मुनिः समुपोढेषु कामेषु निरपेक्षः परिव्रजेत् एक एव चरेन्नित्यं सिद्ध्यर्थमसहायवान् सिद्धिमेकस्य सम्पश्यन् न जहाति न हीयते अनग्निरनिकेतस्यात् ग्राममन्नार्थमाश्रयेत् उपेक्षको शङ्कुसुको मुनिर्भावसमाहितः कपालं वृक्षमूलानि कुचेलमसहायता समता चैव सर्वस्मिन् एतन्मुक्तस्य लक्षणम् नाभिनन्देत मरणं नाभिनन्देत जीवितं कालमेव प्रतीक्षेत निर्देशं भृतको यथा ग्रैष्म्यान् हैमन्तिकान् मासान् अष्टौ भिक्षुर्विचक्रमेत् दयार्थं सर्वभूतानां वर्षास्वेकत्र संवसेत् नासूर्यं हि व्रजेन्मार्गं नादृष्टां भूमिमाक्रमेत् परिभूताभिरद्भिस्तु कार्यं कुर्वीत नित्यशः सत्यां वाचमहिंस्राञ्च वदेदनपकारिणीं कल्कापेतामपरुषाम् अनृशंसामपैषूणाम् 41st to 45th shloka of 6th adhyaya Manusmriti. दृष्टिपूतं न्यसेत् पादं वस्त्रपूतं जलं पिबेत् सत्यपूतां वदेत् वाचं मनःपूतं समाचरेत्
अतिवादांस्ति तिक्षेत नावमन्येत कञ्चन न चेमं देहमाश्रित्य वैरं कुर्वीत केनचित् क्रुध्यन्तन्न प्रतिक्रुध्येत् आकृष्टः कुशलं वदेत् सप्तद्वारावकीर्णाञ्च न वाचमनृतां वदेत् अध्यात्मरतिरासीनो निरपेक्षो निरामिषः आत्मनैव सहायेन सुखार्ती विचरेदिह न चोत्पातनिमित्ताभ्यां न नक्षत्राङ्गविद्यया नानुशासनवादाभ्यां भिक्षां लिप्सेत कर्हिचित् 46th to 50th shloka of 6th adhyaya Manusmriti. न तापसैर्ब्राह्मणैर्वा वयोभिरपि वाश्वभिः आकीर्णं भिक्षुकैर्वाण्यैः अगारमुपसंव्रजेत् क्लृप्तकेशनखश्मश्रु पात्रीदण्डीकुसुम्भवान् विचरेन्नियतो नित्यं सर्वभूतान्यपीडयन् अतैजसानि पात्राणि तस्य स्युर्निर्वणानि च तेषामद्भिस्मृतं शौचं चमसानामिवाध्वरे अलाभुं दारुपात्रञ्च मृण्मयं वैदलं तथा एतानि यतिपात्राणि मनुस्वायं भुवो ब्रवीत् एककालं चरेद्भैक्ष्यं न प्रसज्जेत विस्तरे भैक्ष्ये प्रसक्तो हि यतिः विषयेष्वपि सज्जति 51st to 55th shloka of 6th adhyaya Manusmriti. विधूमे सन्नमुसले व्यङ्गारे भुक्तवज्जने वृत्ते शरावसम्पाते भिक्षां नित्यं यतिश्चरेत् अलाभेन विषादी स्यात् लाभे चैव न हर्षयेत् प्राणयात्रिकमात्रः स्यात् मात्रासङ्गाद्विनिर्गतः अभिपूजितलाभांस्तु जुगुप्सेतैव सर्वशः अभिपूजितलाभैश्च यतिर्मुक्तोऽपि बध्यते अल्पान्नाभ्यवहारेण रहस्थानासनेन च ह्रियमाणानि विषयैः इन्द्रियाणि निवर्तयेत् इन्द्रियाणां निरोधेन रागद्वेषक्षयेण च अहिंसया च भूतानाम् अमृतत्वाय कल्पते 56th to 60th shloka of 6th adhyaya Manusmriti. अवेक्षेत गतिर्नॄणां कर्मदोषसमुद्भवाः निरये चैव पतनं यातनाश्च यमक्षये विप्रयोगं प्रियैश्चैव संयोगं च तथा प्रियैः जरया चाभिभवनं व्याधिभिश्चोपपीडनं देहादुत्क्रमणं चास्मात् पुनर्गर्भे च सम्भवम् योनिकोटिसहस्रेषु श्रुतिश्चास्यान्तरात्मनः अधर्मप्रभवं चैव दुःखयोगं शरीरिणां धर्मार्थप्रभवं चैव सुखसंयोगमक्षयम्
सूक्ष्मताञ्चान्ववेक्षेत योगेन परमात्मनः देहेषु च समुत्पत्तिम् उत्तमेष्वधमेषु च 61st to 65th shloka of 6th adhyaya Manusmriti. दूषितोऽपि चरेद्धर्मं यत्र तत्राश्रमे रतः समः सर्वेषु भूतेषु न लिङ्गं धर्मकारणम् फलं कतकवृक्षस्य यद्यप्यम्बुप्रसादकं न नामग्रहणादेव तस्य वारि प्रसीदति संरक्षणार्थं जन्तूनां रात्रावहनिवासदा शरीरस्यात्यये चैव समीक्ष्य वसुधां चरेत् अह्नारात्र्या च यान् जन्तून् हीनस्त्यज्ञानतो यतिः तेषां स्नात्वा विशुद्ध्यर्थं प्राणायामान् षडाचरेत् प्राणायामा ब्राह्मणस्य त्रयोऽपि विधिवत्कृताः व्याहृतिप्रणवैर्युक्ता विज्ञेयं परमं तपः 66th to 70th shloka of 6th adhyaya Manusmriti. दह्यन्ते ध्यायमानानां धातूनां हि यथा मलाः तथेन्द्रियाणां दह्यन्ते दोषाः प्राणस्य निग्रहात् प्राणायामैर्दहेद्दोषान् धारणाभिश्च किल्बिषः प्रत्याहारेण संसर्गान् ध्यानेनानिश्चरान् गुणान् उच्चावचेषु भूतेषु दुर्ज्ञेयामकृतात्मभिः ध्यानयोगेन सम्पश्येत् गतिमस्यान्तरात्मनः सम्यक् दर्शनसम्पन्नः कर्मभिर्न निबध्यते दर्शनेन विहीनस्तु संसारं प्रतिपद्यते अहिंसयेन्द्रियासङ्गैः वैदिकैश्चैव कर्मभिः तपश्चरणैश्चोग्रैः साधयन्तीह तत्पदम् 71st to 75th shloka of 6th adhyaya Manusmriti. अस्थिस्थूणं स्नायुयुतं मांसशोणितलेपनं चर्मावनद्धं दुर्गन्धि पूर्णं मूत्रपुरीषयोः जराशोकसमाविष्टं रोगायतनमातुरं रजस्वलमनित्यं च भूतावासमिमं त्यजेत् नदीकूलं यथा वृक्षो वृक्षं वा शकुनिर्यथा तथा त्यजन्निमं देहं कृच्छ्राद्ग्राहाद्विमुच्यते प्रियेषु स्वेषु सुकृतम् अप्रियेषु च दुष्कृतं विसृज्य ध्यानयोगेन ब्रह्माभ्येति सनातनम् यदा भावेन भवति सर्वभावेषु निःस्पृहः तदा सुखमवाप्नोति प्रेत्यचेह च शाश्वतम् 76th to 80th shloka of 6th adhyaya Manusmriti. अनेन विधिना सर्वान् त्यक्त्वा सङ्गाच्छनैः सर्वद्वन्द्वविनिर्मुक्तो ब्रह्मण्येवावतिष्ठते ध्यानिकं सर्वमेवैतत् यदेतदभिशब्दितं
न ह्यनध्यात्मवित् कश्चित् क्रियाफलमुपाश्नुते अधियज्ञं ब्रह्म जपेत् आधिदैविकमेव च आध्यात्मिकं च सततं वेदान्ताभिहितं च यत् इदं शरणमज्ञानाम् इदमेव विजानताम् इदमन्विच्छतां स्वर्गम् इदमानन्त्यमिच्छताम् अनेन क्रमयोगेन परिव्रजति यो द्विजः स विधूयेह पाप्मानं परं ब्रह्माधिगच्छति. 81st to 85th श्लोका of 6th अध्याय मनुस्मृति. एष धर्मोऽनुशिष्टो वो यतीनां नियतात्मनां वेदसन्न्यासिकानां तु कर्मयोगं निबोधत. ब्रह्मचारी गृहस्थस्य वानप्रस्थो यतिस्तथा ये ते गृहस्थप्रभवाः चत्वारः पृथगाश्रमाः सर्वेऽपि क्रमशस्त्वेते यथाशास्त्रं निषेविताः यथोक्तकारिणं विप्रं नयन्ति परमां गतिम्. सर्वेषामपि चैतेषां वेदस्मृतिविधानतः गृहस्थ उच्यते श्रेष्ठः स त्रीनेतान् बिभर्तिः. यथा नदीनदाः सर्वे सागरे यान्ति संस्थितिं तथैवाश्रमिणः सर्वे गृहस्थे यान्ति संस्थितिम्. 86th to 90th श्लोका of 6th अध्याय मनुस्मृति. चतुर्भिरपि चैवैतैः नित्यमाश्रमिभिर्द्विजैः दशलक्षणको धर्मः सेवितव्यः प्रयत्नतः. धृतिः क्षमा दमोस्तेयं शौचमिन्द्रियनिग्रहः धीर्विद्या सत्यमक्रोधो दशकं धर्मलक्षणम्. दशलक्षणानि धर्मस्य ये विप्राः समधीयते अधीत्य चानुवर्तन्ते ते यान्ति परमां गतिम्. दशलक्षणकं धर्मम् अनुतिष्ठन् समाहितः वेदान्तं विधिवत् श्रुत्वा सन्न्यसेदनृणो द्विजः. सन्न्यस्य सर्वकर्माणि कर्मदोषानपानुदन् नियतो वेदमभ्यस्य पुत्रैश्वर्ये सुखं वसेत्. सन्न्यसेत् सर्वकर्माणि वेदमेकं न सन्न्यसेत् वेदसन्न्यासतः शूद्रः तस्माद्वेदं न सन्न्यसेत्. एवं सन्न्यस्य कर्माणि स्वकार्यपरमो स्पृहः सन्न्यासेनापहत्यैनः प्राप्नोति परमां गतिम्. एष वोभिहितो धर्मः ब्राह्मणस्य चतुर्विधः पुण्यो क्षयफलः प्रेत्य राज्ञां धर्मं निबोधत. इति मानवे धर्मशास्त्रे भृगुप्रोक्तायां संहितायां षष्ठोऽध्यायः 91st to 97th श्लोका of 6th अध्याय मनुस्मृति. Here ends 6th chapter.